अथ एकादशोऽध्यायः श्री सद्गुरुर्वाच दुष्टाश्च पामरमूढाः सदाचार विवर्जिताः अचिरेणैव सत्सङ्गात् पूयन्ते ते यदृच्छयाः न तथा साङ्ख्ययोगाभ्याम् न यज्ञैः न व्रतादिभिः यथा सत्सङ्गमात्रेण भूयते करणाशयः घोरे कलौ युगे नृणां विश्वासं नैव कुर्वतां पापाचारेण युक्तानां पावनं साधुसेवनं तितिक्षवः कारुणिका निःस्वार्थे चरिताश्च ते पावयन्ति जगत् सर्वं साधवः साधुभूषणाः स्वयं नारायणो देवः पादरेणुं सतामपि श्रद्धया शिरसा धत्ते किं पुनर्मादृशा नराः पादप्रक्षालितं तीर्थं साधूनां यः पिबेन्नरः स पुण्यात्मा महाभागः सर्वतीर्थमयो ननु यः पूजयेद् भागवतान् स्मृत्वा साक्षात् जनार्दनम् तस्मै भक्तवरिष्ठाय ददाति आत्मानमेव सः यस्यान्नम् अल्पमेवापि निहितं वैष्णवोदरे महापातकयुक्तोऽपि यातनां नैव गच्छति यदृच्छयापि यः साधुम् अजानन्नपि पश्यति तं पश्यति कृपासिन्धुः कृपया भक्तवत्सलः उत्तिष्ठति च यो दृष्ट्वा बहुमानेन वैष्णवान् संसारसागरात् घोरात् तम् उद्धरति माधवः यः कुर्यात् अञ्जलिं दृष्ट्वा पुण्यश्लोकस्य किङ्करान् अञ्जलिं सर्वदा तस्मै कुर्वन्ति निखिलासुराः प्रदक्षिणं च यः कुर्यात् सज्जनान् सुप्रसन्नतिः लभ्यते तेन सर्वं तत् भूप्रदक्षिणजं फलं विलुठन् भक्तवर्याणां पादरेणुषु विह्वलः वशं करोति गोविन्दं योगिनामपि दुर्लभम् सहस्रजिह्वो नागेन्द्रः साधु माहात्म्यमुत्तमम् वक्तुं नैव हि शक्नोति तन्मया वर्ण्यते कथम् मथुरायां महामूर्खो दुराचारपरायणः सत्सङ्गविमुखो दुष्टः साधुनिन्दा कुतूहलः श्रीधरस्वामीति विख्यातः कश्चिदासीत् धनोन्मदः नास्तिको डाम्बिको लोभी लीनया पापकृत्सदा कदाचित् विठ्ठलेशस्य प्रख्यातं पावनं यशः श्रुत्वापि असूयया मूर्खः प्राप कोपम् अकारणम् तदा खलजनैः साकं विठ्ठलेशम् उपेयिवान् नालिकेरफलं शून्यम् आदाय प्रहसन् कलः समर्पयित्वा तस्मै तत् प्राञ्जलिश्च विनीतवद् अन्तः परिहसन्मूढः तस्थावग्रे महात्मनः खण्डद्वयं च संयुक्तं नालिकेरस्य विठ्ठलः शून्यं तत् कृत्रिमं वेद श्रीनाथस्य प्रसादतः तस्मै प्रसादरूपेण प्रहसन् साधु सत्तमः तद्दत्त्वा विठ्ठलः प्राह भुक्त्वै तत् ज्ञानवान् भव सद्य एव अग्रहीद्दुष्टः साधुनिन्दा कुतूहलात् अपश्यत् पूर्णमेवेतत् नालिकेरं तु कृत्रिमं परमाशर्यसंयुक्तो विठ्ठलेशस्य चेष्टितात् सद्य एव प्रसन्नात्मा तमेव शरणं ययो श्रीधरस्वामी उवाच शरणं भव मे नाथ पामरोऽहं महामते अजानं स्तव माहात्म्यं
अपराध कृतः प्रभो मादृशानां विमूढानां अल्पज्ञानां च पापिनां प्रबोधनायैव भवान् चरति क्षितिमण्डले साधूनां दर्शनं पुण्यम् इति सत्यवती श्रुतिः तव दर्शनमात्रेण पूतुहं वैष्णवोत्तमा कृष्णभक्तिं प्रदायैव पाहि मां शरणागतं तव सन्निधिमप्राप्य व्यर्थं नायुर्गतं हिमे स्मरामि मम पापानि प्रायश्चित्तं न वेद्म्यहं शरणं त्वां प्रपद्येहं रक्ष रक्ष जगद्गुरो श्री सद्गुरुर्वाच इत्युक्त्वा बाष्पपूर्णाक्षः श्रीधस्वामी पपातज विठ्ठलेशस्य पदयोः साधुमण्डलसेवयोः तम् उत्थाप्य कृपासिन्धुः खलोद्धारणतत्परः उवाच विठ्ठलेशश्च परमं तत्त्वमुत्तमम् श्रीविठ्ठलनाथ उवाच उत्तिष्ठाय वैष्णवोऽसि त्वं कृपापात्रमसि प्रभोः नास्ति ते पापलेशोऽपि श्रीनाथस्य प्रसादतः न कश्चित् अघवन् लोके श्रीनाथस्य तु सन्निधौ यन्नाम कीर्तनं लोके सर्वपापविनाशनम् ब्रह्मघ्नश्च सुरापश्च परदाररतोऽपि वा न याति नरकं घोरं कृत्वा तन्नाम कीर्तनम् भक्तिरेव परालोके कृष्णसायुज्यदायिनी प्रतिज्ञा किल कृष्णस्य न मे भक्तः प्रणश्यति तस्मात् अहर्निशं कुर्वन् मुरारेर्नाम कीर्तनम् पुरुषार्थान् अवाप्नोति नामस्मरणमात्रतः त्यक्तधर्मार्थकामस्त्वं वसन्ने गोवर्धने गिरौ प्रेम भक्ति परो भूत्वा श्रीनाथं भज सन्ततम् श्री सद्गुरुर्वाच संसार सागरादेश विठ्ठलेन समुद्रुतः विरक्तः प्राप शैलेन्द्रं श्रीनाथं शरणं गतः क्षमावान् समदर्शी च विरक्तो विजितेन्द्रियः यदृच्छालाभ सन्तुष्टः कृष्णकीर्तन तत्परः अन्तःप्रज्ञो भावुकश्च लोकवेदपराङ्मुखः विठ्ठलेश प्रसादेन महाभागवतोऽभवत् तद्भक्तिवशमापन्नः श्रीनाथो भक्तवत्सलः प्रददौ दर्शनं साक्षात् आत्मनःसुरदुर्लभं तस्य लीलां रसमयीं गायन् भक्त्या दिने दिने आनन्दसागरे मग्नो न सस्मार जगत्त्रयं दुराचारः पुरा भूत्वा महाभागवतोऽभवत् एवमेव हि माहात्म्यं प्रत्यक्षं दृश्यते सदाम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा इति श्री श्रीकृष्णप्रेमि महाप्रभुविरचिताय श्रीवैष्णवसंहिताय सप्तमभागे श्रीधस्वामिचरितं नाम एकादशोऽध्यायः जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।